प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। पञ्चमं परमात्माय, षष्ठमं च शिरिडीवासिने, सप्तमं सद्गुरुनादाय, अष्टमं अनाथनादवे। नवमं निराडम्बराय, दशमं दत्तावतारिणे, एतानि दशनामानि त्रिसन्ध्यं यः पठे नरः। नवमं निराडम्बराय।